ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगैर्युञ्जन्मत तदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। नानन्तेऽहं सविज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वनेकभूयोऽन्यत् नादौ यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यदति सिद्धये यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरस्तथा। अपरेयमितस्त्वन्यां प्रकृतिर्विद्धि मे परां जीवभूतामग भागो ययेदन्धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कार कृष्णस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं शूद्रे मणिगण इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणव सर्ववेदेषु सप्तके पौरुषन्निरुषु पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतो भूतानां भित्ति पार्थ सनातनं बुद्धिमतामस्मि तेजस्वी नामकं बलं बलवताञ्चाकं कामरागविवर्जितं धर्मावृतो भूतेषु कामेऽस्मि भरतर्षभ। ये चैव सात्विका भावाः राजसास्ता तामसास्स ये मध्ये वेदितान् विद्धि न त्वकण्ठेषु ते मयि त्रिभिर्गुणमयै भावैः येऽपि सर्वमिदं जगत् मोहितन्नाभिजानाति मामेप्यः परमव्ययं दैवीह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रबध्यन्ते मायामेदान्तरन्ति ते तमान् दुष्कृतिनो मूढाः प्रबध्यन्ते नराधमाः माययापकृतज्ञानाः आसुरं भावमाश्रिताः सदुर्विधा भजन्ते मां सुना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानि नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानि नोत्यर्थम् अहं स मम प्रियः। उदारा सर्व एवैते नानि त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवायुनोत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति सा महात्मा सुदुर्लभः
कामैस्तैस्तै कृतज्ञानाः प्रपद्यन्तेऽन्य देवताः तन्नियममास्थाय प्रकृत्या विनियता स्वया यो यान् तनुं भक्तः श्रद्धायार्चितुमिच्छति दस्याचलां श्रद्धां तामेव विदधायकं सा तया श्रद्धया युक्तः तस्याराधनमीकते लभते च तदक्षामान् मयैव विहितान् गीतान् अन्धवत् फलं तेषां तद्भवत्यल्प मेधसां देवान् देवयशो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते मामुभूतयः परं भावमजानन्तः ममाव्ययमनोत्तमं नागं प्रकाशः सर्वस्य मायास मावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मान् तु वेद न कश्चन इच्छान् वेष समुद्धेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तकदं पापं सनानां पुण्यकर्मणां ते त्वन्त्वमोहनिर्मुक्ताः भजन्ते मां दृढवृताः चरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्म तत्विदु कृष्णम् अध्यात्मं कर्म साखिलं साधिभूताधि दैवं मां जाधीयज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधुर्युक्तचेतसः ॐ दक्षदिति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे ज्ञान योगो नाम सप्तमोऽध्यायः। ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षर ब्रह्म योगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम हतिभूतं किं प्रोक्तम् हधिदैवं किमुच्यते हधि यज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रियाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भवकरग विसर्ग कर्म संस्नितक हदिभूतं क्षरो भावक पुरुषश्चाधिदैवतं हदियज्ञोकमेवात्र देहे देहभृदाव वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं यः प्रियाति स मद्भावं याति नास्त्यन्त्रं संशयः यौ वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर शुद्धय च मय्यर्पितमनो बुद्धिः
रामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यकामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समनुस्मरेत्यग सर्वस्य तातारमसिन्त मचिन्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रियान्नकाले मनसा चलेन भक्त्या युक्तो योगफलेन चैव भ्रुवोर्मध्ये प्राणमवेश्य संयत् सतं परं पुरुषमुपैति दिव्यम् यदक्षरो वेदविदो वदन्ति विशन्ति यद्यदयो विदारा विदा वीदरागाग यदि छन्दो ब्रह्मचर्यं सरन्ति तत्ते पदं शङ्करकेन प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोकृति निरुध्य च मोधिन्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याकरत् मामनुस्मरन् यः प्रयाति याय स याति गतिम् अनन्यसेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमस शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः ब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुभेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अगर्यत् ब्रह्मणो विदुः रात्रियुगसहस्रान्तां देको रात्रविदो जनाः अव्यक्तात् व्यक्तयो तयस् सर्वाग प्रभवन् यगरागमे रात्रिर्यागमे प्रलीयन्ते तत्रैव यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा प्रलीयते रात्रिर्यागमेव पार्थ प्रभवत्याग रागमे परतस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यसु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तत्धाम परमं मम पुरुषं च परापार्थ भक्तिया लभ्यस्त्वनन्यया यस्यान् तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले आवृत्तिं चैव योगिनः प्रियादयान्ति तन्कालं वक्ष्यामि भरतर्षभ अग्ने ज्योतिरगः शुक्लः जन्मास उत्तरायणं तत्र प्रयात गच्छन्ते ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः जन्मास दक्षिणायनं तत्र सान्त्रमसज्ञ ज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गतिख्येते सुगतः शाश्वते मते एकयान्य नावृत्तिम् अन्यया वर्तते पुनः नैते श्रुतिमार्थ जानन् योगी मुह्यति कश्चन
तस्मा सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपसु सैव दानेषु यत्पुण्य फलं प्रतिष्ठम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थान्मुखैति साध्यम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। ओम श्री परमात्मने नमः। हत नवमोऽध्यायः। राजविद्या राजबुद्ध्या योगः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याय न शूयवे नानौ विज्ञानसहितं यज्ञात्वा मोक्षयसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमन्त धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धता न पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमान्निवर्तन्ते मृत्यु संसारवर्त्मनि मया ततमिदौ सर्वं जगदौ व्यक्तमूर्तिना मस्थानि सर्वभूतानि नाचाकन्ते स्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतपृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायो सर्वत्र गोमकान् तथा सर्वाणि भूतानि मस्तानि नित्युपधारय सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिकं कृष्णम् अवशं प्रकृतेर्वशात् न समान्तानि कर्माणि निवर्तन्ते धनञ्जय उदासीन नवदासीनम् असक्तन्तेषु कर्मसु मयाध्यासेन प्रकृतिः शूयते ससराचरं येदु नानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरं मोघकर्मणः मोघज्ञानविषेदसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः मगात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्ति यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यदन्तस्य दृढवृदाः नमस्त्यन्तश्च मां भक्तिया नित्ययुक्ता उपासते ज्ञानायज्ञेन साभ्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अगं क्रतुरगस्यज्ञः स्वाधागमगमौषधं मन्त्रोगमगमेवाख्यम् अगमग्निरगं स्फुतं पितागमस्य जगदग माता धाता पितामहः वेद्यं पवित्रमोङ्कारक रुक्षामाय सुरेव च कदित् पार्थप्रभः साक्षी निवासः शरणं सुकृत् प्रभव प्रलयस्थानं निधानं बीजमव्ययम्
ताभां यगमगौ मगौ वर्षं नेतृग्नां सृजामि च अमृतं चैव मृत्युश्चैव मिथुस्य सदसच्चागमर्जुन त्रैविद्या मां सोमया भूतपापाक यज्ञैरिष्ट्वा युवर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति निव्यान्ति विदेव भोगान् तेदं भुक्त्वा स्वर्गलोकौ विशालं क्षीणे पुण्ये मर्त्यलोक विशन्ति एवन्त्री धर्ममनुप्रपन्नाक कदा कथं काम लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ति विधिपूर्वकम् अहं हि सर्व यज्ञानां भोक्ता स प्रभुरेव च न तु मामभिजानन्ति तद्वेदानानस्य वन्ति ते यान्ति देवो व्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मध्याजिनोऽभि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तियुपकृतम् अस्नामि प्रियतात्मनः यत्करेषु यतस्नासि यज्जुहोसि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभव फलैरेवं मोक्षयसे कर्मबन्धनैके संन्यासयोगयुक्तात्मा विमुक्तो मामुपैक्ष्यसे समोघं सर्वभूतेषु न मेत्येष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु साप्यहम् अभिधेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः संयज्ञवसितो हि सः क्षिप्रं भवति धर्मात्मा शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति या मां हि पार्थव्यपाश्रित्य ये स्युपापयोनयः स्त्रियो वैश्यास्तथा शूद्राः स्तेऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्याः भक्ता राजर्षयन्त यस्तथा अनित्यमासु कल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ओं दर्शदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे राजविद्या राजगुह्यो न योग राजगुह्य योगो नाम नवमोऽध्यायः। ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूति योगः। श्री भगवानुवाच भूय भूय महाभागो शृणु मे परमं वसक यत्येकं प्रीयमाणाय वक्ष्यामि चिरकाम्यया
हितकाम्यया न मे विदुसुरकणाग प्रभवन्नमघर्षयः अगमाधिर्हि देवानां महर्षीणां च सर्वसः यो मामजमनादिञ्च वेत्ति लोकमहेश्वरम् अहं मूढस्य मध्येषु सर्वभावै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा क्षमा सत्यं तमः सुखं दुःखं भवो भावः भयं च भयमेव च अहिंसा समदा तुष्टिः तपोदानैयशो यशः भवन्ति भावा भूतानां मत्त एव पृथक्विताः महर्षयः सप्त पूर्वे सत्वारो मनवस्तथा मद्भावा मानसा जाताः येषाल्लोक इमा प्रजाः एताव विभूतियोगञ्च मम यो वेति तत्पदः शोभिकम्बेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मत्कद प्राणाः बोधयन्त परस्परं कथयन्तः समानित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तदामि बुद्धियोगन्तं यो न मामुपयान्ति ते देशामेवानुकम्पातम् अगमज्ञानजन्तमग नाशायां यात्म भावस्ते भावस्तक नानदीपेन भास्वता अर्जुनोवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजौ विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः वयं चैव प्रविशिमे सर्वमेतत्कृतं मन्ये यत्मांस वदसि केशव न हि ते भगवन् व्यक्तिं विदो देवानदानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पदे वक्तुमर्कस्य शेषेण दिव्याख्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् निमास्त्वा व्याप्य तिष्ठसि ततो वेत्यामगस्योगिन् त्वां सदा चिन्तयन् केषु स्वभावेषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्री भगवानुवाच अन्तते कथयिष्यामि दिव्याख्यात्मविभूतयः प्रधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा कुडाकेश सर्वभूताश यस्थितः अहमादिस्मध्यञ्च भूतानामन्त एव च आदित्यानामगो विष्णुः ज्योतिषां रविरं सुमान् मरीषिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मदस्सास्मि भूतानामस्मि चेतना श्रोत्राणां शङ्करस्सास्मि वित्तेषो
वित्तो वित्तेषु यक्ष यक्ष रक्षा रक्षा शाम वसूनां भावकस्तास्मि मेरुस्सु शिखरिणामहं पुरोदशाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनमहं स्कन्दक सरसामस्मि सागरक महर्षीणां भृगुरहं गिरामस्त्येकमक्षरं यज्ञानां च भयज्ञोऽस्मि स्थावराणां हिमालयः अस्वत्थः सर्व वृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धतानां कपिलो मुनिः उच्चैस्रवसमस्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहवो वज्रं धेनु आयुधानामहवो वज्रं धेनूनामस्मि कामधुक् प्रजनस्सास्मि गन्धर्वः सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमासास्मि यमसंयमतामहं प्रह्लादस्सास्मि दैत्यानां कालं कलयतामहं मृणुकानं च मृगेन्द्रोऽहं वैनय तेयश्च पक्षिणां पवनपवतामस्मि रामशत्रकृततामहं जषाणां मकरश्चास्मि स्रोतासामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुनम् अध्यात्मविद्यानां वादाप्रवदतामहम् अक्षराणामकारोऽस्मि त्वन्सामासिकस्य च अहमेवाक्षयं कालः धाताहौ विश्वतो मुखः मृत्युः सर्वकरश्चाहम् उद्भवश्च भविष्यतां कीर्तिः श्रीर्वाक्शनारीणां स्मृतिर्मेधा क्षमा बृहत्साम तथा सां नाम गायत्री सन्तसामहम् मासानां मार्गशीर्षोकं ऋदुना कुसुमाकरः त्र्युदंसलयतामस्मि तेजस्वीनामहं जयोऽस्मि व्यवसायोऽस्मि सायोस्मि सत्वं सत्त्ववदामहं विष्णीना वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामभ्यगौ व्यासः कवीनामुषणा कविः दण्डो दमयदतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानवदामहं यच्छापि सर्वभूतानां बीजं तदा कमर्जुन न दास्ति विना यस्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष धूते सत देशद प्रोक्तः विभूतेर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमतोर्जितमेव वा तत्तदेवागच्छत्वं मम तेजोंस संभवम् अथवा बहुनैतेन
तेन तेन ज्ञानेन तवार्जुन वेष्टव्यागमिदं कृष्णं यो एकांसेन विधुतोक जगत्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूप दर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमन्यात्मा संज्ञितं यत्त्वा योक्तौ वसस्तेन मोहो यौ विगतो मम भवाभ्ययौ किभूतानां श्रुतौ विस्तरशो मया इत्थः कमलभद्राक्ष माहात्म्यमभिशाव्ययम् एवमेतत् यदार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवानुवाच पश्य मे पार्थरूपाणि सदशोत्था सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यत्तृष्टपूर्वाणि पश्यासर्याणि भारत इकैकस्तं जगत्कृष्णं पश्याद्य ससराचरम् इमदेहे गुडाकेश यच्चाद्यत् द्रष्टुमिच्छसे न तु मां शाक्ये द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं तथामि ते चक्षुः पश्य मे योगमेश्वरं। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिके दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुद्धं दिव्यामाल्याम्बरधरं दिव्याकन्धानुलेपनं सर्वमयं देवम् अन्तौ विश्वतो मुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशे सा स्यात् वासस्तस्य महात्मनः तत्रैकस्तज्जन जगत्कृष्णं प्रविभक्तमनेकथा अपश्यद्देव देवस्य शरीरे पाण्डवस्तथा दस्य च विस्मयाविष्टः कृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभासिता। अर्जुनोवाच पश्यामि देवांस्तव देवदेहे सर्वां तदा भूतविशेषसङ्कान् ब्रह्माण्डमीशं कमलासनस्थं ऋषींश सर्वान् रगांस दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्नमत्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप क्रीडिनं कदिनं च किरणं च क्रीडिनं कदिनं च किरणं च देशो राशिसिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्गद्युमप्रमेयं त्वमक्षरं परमो वेदितव्यं त्वमस्य विश्वस्य परन्निधानं
त्वमव्ययस् शाश्वधर्म धर्म गोप्ता सनातनस्त्वं पुरुषो मधो मे अनादिमत्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां तीर्थसुकुताशवक्त्रं स्वतेजसा विश्वमिदन्तमन्दं द्यावा पृथिव्योरिदमन्त्रं हि व्याप्तन् त्वयैकेन दिशश्च सर्वाग दृष्ट्वा त्रिभुतं रूपमुक्त्रन्तवेदं लोकत्रयं प्रव्यतितं महात्मन् अमीहि त्वां सुरसङ्घा गविसन्ति केचिद्भीता प्राञ्जलयो कृणन्ते स्वस्तेत्युक्त्वा महर्षि सिद्धसङ्घाः स्वन्ते त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यवसवो ये साध्याः विश्वेस्विनौ मर्दशोष्म पास गन्धर्वयक्षाक्षुर सिद्धसङ्घाः वीक्षन्ते त्वा विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बाहुरुपातं बहूदरं बहुतंष्ट्राकरालं दृष्ट्वाले लोका प्रवर्तितास्तागं नभस्पृशन् दीप्तमनेकवर्णं व्याक्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिर्न विन्दामि शमञ्च विष्णो करालानि च ते मुखानि दृष्ट्वैकालानल सन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी सत्वान् धृतराष्ट्रस्य तपुत्राः सर्वे सखैवावनिपालसङ्गैः भीष्मो द्रोणं सूतपुत्रस्तथासौ सखास्मदीयैरभियोधमुक्तैः वक्राणि ते त्वरमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्नानि दशानान्तरेषु सन्तृष्यन्ते जूनितैरुत्तमाङ्गैः यथा नदीनां बहुवोऽम्बुवेगाः समित्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विसन्ति वक्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलं वलनं पतङ्गाः विसन्ति नाशाय स्मृतवेगाः तथैव नाशाय विसन्ति लोकाः न तवापि वक्त्राणि सम्मृतवेगाः लेलेख्यशेखरस मानस समन्तात् लोकान् समुद्रावदनैश्वलद्भिः तेजोऽपिरापूर्वजगसं समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो भावस्तवोग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपक नमोस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यन् न हि प्रजानामि तव प्रवृत्तिं श्री भगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाकर्तुमिह प्रवृत्तः
ऋतेभित्वान्नभि न भविष्यन्ति सर्वे ऋतेभित्वान् न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् पुंक्षव राज्यं समृद्धं मयैवैते निगता पूर्वमेव निमित्तमात्रं भव सव्यवासासिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योद्धवीरान् मया गतास्त्वं च किमाव्यतिष्ठाः युध्यस्व चेदासि रणेश पत्नान् संजय उवाच एतच्छ्रुत्वा वदनं केशवस्य कृताञ्जलिर्वेपमानक्रीडी नमस्कृत्वा भूय एवाह कृष्णं जगद्गदं भीद प्रणम्य अर्जुन उवाच स्थाने ऋषिकेशस्तव प्रकीर्त्या जगत्प्रहृष्य यनुराज्यते च रक्षांसि भीदान्निति श्रोत्रवन्ते सर्वे नमस्यन्ति स सिद्धसङ्काः कस्माच्च तेन नमेरन् महात्मन् करीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्त देवेश जगन्निवास त्वमक्षरं सदा सत्तत्परयत् त्वमादिदेव पुरुष पुराणक त्वमस्य विश्वस्य परन्निधानं वेतासि वेद्यं च परं च धाम दिव्या तदौ विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुण शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादतः पृष्ठतस्ते नमोऽस्तु ते सर्वदा एव सर्व अनन्तवीर्यमिदविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वगा सखेति मत्वा प्रजभस्य दुःखं के कृष्णा के यादव के सखेति अजानता महिमानन्तवेदं मया प्रमादात् प्रणयेन वापि यच्चावकाशात् मसत्कृततोऽसि विहारचय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षम् तत्ताक्षामयि त्वाम् अगमप्रमेयम् पितासि लोकस्य सरासरस्य त्वमस्य भूज्यस्य कुरुर्करीयान् समोस्त्वय्यप्यधिकच्च कुतान्यगः लोकत्रयेऽप्य प्रतिमप्रभाव तस्मात् प्रणयं यत् प्रणिधाय कायं प्रसादये त्वामघमीशमीढ्यं पितेव पुत्रस्य सखेव सख्युः प्रियप्रियायार्कसि देव सोढुम् अदृष्टपूर्वं
कृषितोऽस्मि दृष्ट्वा अदृष्टपूर्वं कृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास क्रीडिनं कदिनं चक्रञ्च सक्रहस्तम् इच्छामि त्वां द्रष्टुमकण्ठतैव तेनैव रूपेण सदुर्भुजेन सहस्राभागो भव विश्वमूर्ते श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयो विश्वमनन्त माध्यं यन्मे त्वमन्त्येन दृष्टपूर्वं न वेदयज्ञात्य यनैर्न तानैर्हि न च क्रियाभिर्न तपोभिरुक्तैः एवं रूपं शक्य अगन्निर्लोके द्रष्टुन्त्वदन्येन गुरुप्रवीरा मा देव्यथामास विमुढा भावः दृष्ट्वा रूपं घोरमितृष्म ममेथं व्यपेत विप्रिय मा देव्यथामाच विमुढा भावः दृष्ट्वा रूपं घोरमितृं ममेथं व्यपेत विप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनौ वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः संज्ञ मगात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमसौहृदः ससेता प्रकृतिं च गतः श्रीभगवानुवाच स्तुदर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यसरूपस्य नित्यं दर्शनकाङ्क्षणिक नागौ वेदै तपसा न धानेन न शेज्यया शक्य एव स्थितो द्रष्टुं दृष्ट्वानसि मायथा भक्तिया त्वनन्यया शक्य असमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरैः सर्वभूतेषु यः स मामेति पाण्डवा ओम दशदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शन योगो नाम एकादशोऽध्यायः। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्ति योगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते येषाभ्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये त्वक्षरमनिदेश्यम् अव्यक्तं पर्युपासते
सर्वत्र कमसिन्ध्यञ्च कूटस्थमचलं ध्रुवं संयं येन्द्रियग्रामं सर्वत्र समभूतयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तशे चेतसाम् अव्यक्ता हि कतिर्दुःखं देहवत्र भ्रवाप्यते येद सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुत्थार्थ मृत्यु संसारसागरात् भवामि न सिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदत्स्व मयि बुद्धिर्निवेशय निवसिष्यसि मय्येव अत उत्पन्न संशयः अत सिद्धं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामेच्छाप्तं धनञ्जय अभ्यासेभ्यस मर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि तदभ्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान् श्रेयोहि ज्ञानमप्यात् ज्ञानात् ध्यायनं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्र कुरु कर्ण एव च निर्ममो निरहङ्कारः समदुःख सुखक्षमी सन्तुष्टः सततै योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोकः लोकान्नोद्विजते क्षयः हर्षामर्षमभयोद्वेगैः मुक्तो यस्य स मे प्रियः अनपेक्षः सुशीर्दक्षः उदासीन कदौ यतः सर्वारम्भ परित्यागी योगी मद्भक्तः स मे प्रियः यो न कृष्यति न द्वेष्टि न शोषति न काङ्क्षति शुभ परित्यागी भक्तिमान् यः स मे प्रियः समसद्रौ च मित्रे च तथा मानापमानयोगो शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः तुल्या निन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं ये तु धर्म्यामृतमिदं यदोक्तं पर्युपासते श्रद्धानामत्परमाः भक्ता तेतीव मे प्रियाः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। नमस्कारम्।